आचार्य प्रथम वर्षे अधीयानाः ये छात्राः सन्ति व्याकरणे तेषां प्रथम पत्रमस्ति लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखरः प्रथम पत्रत्वेन निर्धारितः वर्तते। संज्ञा प्रकरणादारभ्य नौ पदांत द्विवचन बरे अलोप सवर्णानुस्वार दीर्घजश्चर विधिषु इति अंतम भवतां प्रथम सत्रार्धे पाठ्यक्रम रूपेण निर्धारितो वर्तते। अद्य मंगलाचरणं पाठ्यते। ग्रंथादौ ग्रंथमध्ये ग्रंथान्ते च मंगलम विधेयम् इति कृत्वा नागेशः मंगलाचरणं लिखति ग्रंथस्य आदौ। तच्च मंगलमस्ति पातंजले महाभाष्ये कृतभूरि परिश्रमः शिवभट्टसुतो धीमान् सती देव्यास्तु गर्भजः याचकानां कल्पतरो ररिकक्ष हुतासनात् शृंगवेरपुराधीशात् रामतो लब्धजीविकः नत्वा फणीशं नागेशः तनुतेऽर्थप्रकाशकं मनोरमो मार्ददेहं लघुशब्देन्दुशेखरम् इति मंगलाचरणं लिखितमस्ति। पातंजले महाभाष्ये पतंजलिना प्रोक्तं पातंजलम तस्मिन् पातंजले महाभाष्ये पतंजलि निर्मित महाभाष्ये कृतभूरि परिश्रमः नागेशस्य विशेषणमस्ति कृतभूरि परिश्रमः। पातंजले महाभाष्ये पतंजलि कृत यन् महाभाष्यं वर्तते तस्मिन् महाभाष्ये कृतभूरि परिश्रमः कृतः भूरि परिश्रमः जेन सह कृतभूरि परिश्रमः कृतमहापरिश्रमः नागेशभट्टेन महान् श्रमः विहितः महाभाष्ये अस्मात् कारणात् कृतभूरि परिश्रमः नागेशः। अथ च कृशः नागेशः शिवभट्टसुतो नागेशः शिवभट्टस्य सुतः नागेशः शिवभट्टस्य पुत्रः नागेशः। एवं प्रतीयते यत् नागेशस्य पितुः नाम शिवभट्टः। अतः उक्तं कि शिवभट्टसुतो धीमान् शिवभट्टस्य पुत्रः सुतः नागेशः पुत्रः नागेशः। अथ च धीमान् नागेशः धी अस्ति अस्य अस्मिन् इति धीमान् बुद्धिमान् नागेशः। धीमान् इति विशेषणं किमर्थं दत्तम्? अस्मात् कारणात् दत्तं यतोहि कृतभूरि परिश्रमः इति विशेषणं दत्तमस्ति। कृतभूरि परिश्रमः इति विशेषणेन ज्ञायते यत् नागेशस्य पार्श्वे मेधा नासीत् अस्मात् कारणादेव महान् श्रमः विहितः तेन। तदानीम् उच्यते नहि एवं नास्ति धीमान् नागेशः अर्थात् तेषां पार्श्वे धी अपि आसीत् बुद्धिरपि आसीत् मेधा अपि आसीत् अतः बुद्धिमान् नागेशः। धीमान् और सती देव्यास्तु गर्भजः सती देव्याः
गर्भेण जायमानः नागेशः, अर्थात एवं प्रतीयते, इत्थं प्रतीयते यत् नागेशस्य मातुः नाम सती देवी आसीत्। नागेश भट्टस्य पितुः नाम किं? तो नागेश भट्टस्य पितुः नाम शिवभट्टः, शिवभट्ट सुतः धीमान्। नागेश भट्टस्य मातुः नाम किं? नागेश भट्टस्य मातुः नाम सती देवी, सती देव्यास्तु गर्भजः। अथ च रामतो लब्धजीविका नागेशः, लब्धा जीविका येन सह लब्धजीविकः। तो रामतः श्रृंगबेरपुराधीशः यह रामः आसीत्, तस्मात् रामात् वृत्ति प्राप्ता आसीत् नागेशेन, अर्थात नागेशेन वृत्ति लब्धा आसीत् रामतः। तो रामतः लब्धजीविका नागेशः। तो नागेशस्य विशेषणं किं किं? कृतभूरि परिश्रमः इति एकं विशेषणं, शिवभट्टसुतः इति द्वितीयं विशेषणं, धीमान् इति तृतीयं विशेषणं, सती देव्यास्तु गर्भजः इति चतुर्थं विशेषणं, अथ च रामतो लब्धजीविकः इति पंचमं विशेषणं। पंचविशेषणानि सन्ति नागेशस्य। तर्हि रामतो लब्धजीविकः कृतिसात् रामात् लब्धजीविकः नागेशः आसीत्। तर्हि रामतः इत्यस्य विशेषणं किमस्ति? तर्हि रामतः इत्यस्य विशेषणं याचकानां कल्पतरो ररिकक्ष हुतासनात्। याचकानां, याचकः जब भवति, भिक्षुकः जब भवति, तो याचकानां कृते कल्पतरुः सदृशः रामः आसीत्। अयं रामः भगवतः रामात् अन्यः रामः अस्ति। स च रामः ज अन्य भगवतः रामात् अन्यः रामः जः स रामः कीदृशः? तर्हि याचकानां कल्पतरोः रामतः इत्यस्य विशेषणं, याचकानां कल्पतरोः रामतः लब्धजीविकः नागेशः। अर्थात जेन प्रकारेण कल्पतरुः सर्वं ददाति याचकेभ्यः, कल्पतरोः पार्श्वे ये याचकाः गच्छन्ति याचनाञ्च कुर्वन्ति, कल्पतरुः सर्वं प्रयच्छति। तद्वत् राम आसीत्, जस्मात् रामात् नागेशेन जीविका लब्धा आसीत्। याचकानां कल्पतरुः, अथ च राम कीदृशः आसीत्? अरिकक्ष हुतासनात्। अरयः एव कक्षः, शुष्क तृणपुञ्जः। शुष्क शब्दस्य अर्थः शुष्क तृणपुञ्जः। अरयः शत्रवः, शत्रवः एव अरयः एव कक्षः, शत्रवः अरयः शत्रवः एव शुष्क तृणपुञ्जः। तत्र हुतासनात्, हुतासन शब्दस्य अर्थः अग्नि। जेन प्रकारेण शुष्क तृणपुञ्जे शुष्के तृणे शुष्केषु तृणेषु अग्निः पतनमात्रेण सर्वाणि शुष्कतृणानि भस्मीकरोति, तेनैव प्रकारेण राम श्रृंगबेरपुराधीशः च राम स च राम तेनैव प्रकारेण आसीत्। शत्रूणां शत्रवः शुष्कतृणपुञ्ज सदृशः वर्तन्ते, तथा च भगवान्, तथा च राम श्रृंगबेरपुराधीशः रामः कीदृशः अस्ति? अग्निसदृशः। अरिकक्ष हुतासनात्, अरिकक्ष हुतासनात् अर्थात अरयः एव
कक्ष शुष्कतृणपुंज तत्र हुतासनमिव तस्मात् हुतासनात् तत्र हुतासनमिव राम वर्तते। शुष्कतृणपुंजे जेन प्रकारेण हुतासनं सर्वाणि शुष्कतृणानि भस्मीकरोति हुतासनं तेनैव प्रकारेण रामः शत्रूणां मध्ये गत्वा सर्वान् शत्रून् भस्मीकरोति। तद्वत् राम वर्तते। अरिकक्ष हुतासनात् रामतः लब्धजीविका नागेशः। अथ च कीदृशात् रामात् लब्धजीविकः। अथ च शृंगबेरपुराधीशात्। पुराधीश शब्दस्य अर्थः राजा। शृंगबेरपुरस्य अधीशः रामः आसीत्। तर्हि शृंगबेरपुराधीशः रामः। शृंगबेरपुराधीशात् रामतः लब्धजीविका नागेशः। तो रामतः इत्यस्य विशेषणं नागेशस्य विशेषणं कति विशेषणानि? 5। पातंजले महाभाष्ये कृतभूरि परिश्रम इति एकं विशेषणं, शिवभट्टसुतः इति द्वितीयं विशेषणं नागेशस्य, धीमान् इति तृतीयं विशेषणं, सतीदेव्यास्तु गर्भज इति चतुर्थं विशेषणम्, अथ च रामतो लब्धजीविकः इति पंचमं विशेषणं। 5 विशेषणानि नागेशस्य सन्ति। अथ च रामतः इत्यस्य कति विशेषणानि? तर्हि रामतः इत्यस्य याचकानां कल्पतरोः इति एकं विशेषणं, अरिकक्ष हुतासनात् इति द्वितीयं विशेषणं, शृंगबेरपुराधीशात् इति तृतीयं विशेषणं। 3 विशेषणानि रामतः इत्यस्य वर्तते। रामतः लब्धजीविका। अथ च फणीसं नत्वा। फणीनाम् ईशः फणीसः। फणी शेषः तेषाम् ईशः फणीसः। फणीसः शिवः। तर्हि फणीसं नत्वा शिवं नत्वा फणीसं नत्वा अथवा तर्हि फणीसं नत्वा। अथ च तनुतेऽर्थप्रकाशकम्। अर्थप्रकाशकम् निखिल अर्थप्रकाशकम्। अर्थस्य प्रकाशकम् अर्थप्रकाशकम्। अर्थप्रकाशकम् इति लघुशब्देन्दुशेखरम् इत्यस्य विशेषणम्। अर्थप्रकाशकं लघुशब्देन्दुशेखरं तनुते नागेशः। अर्थप्रकाशकं लघुशब्देन्दुशेखरं तनुते फणीसं नत्वा नागेशः अर्थप्रकाशकं लघुशब्देन्दुशेखरम्। अथ च लघुशब्देन्दुशेखरम् इत्यस्य विशेषणद्वयं वर्तते। एकं विशेषणम् अर्थप्रकाशकम् अर्थस्य प्रकाशकम्, अपरञ्च विशेषणं मनोरमो मार्गधेयम् इति द्वितीयं विशेषणं। लघुशब्देन्दुशेखरं तनुते। अर्थस्य प्रकाशकं लघुशब्देन्दुशेखरं तनुते और मनोरमो मार्गधेयम् लघुशब्देन्दुशेखरं तनुते। मनोरमो मार्गधेयम् अर्थात मनोरमा अर्थात प्रौढ़ मनोरमा। भट्टोजिदीक्षितेन प्रौढ़ मनोरमा नाम्नी एका टीका वैयाकरण सिद्धांत कौमुद्याः लिखिता। तो प्रौढ़ सा एव प्रौढ़ मनोरमा। मनोरमा पदेन अत्र प्रौढ़ मनोरमा। पदैकदेशप्रयोगः अर्थात जेन प्रकार देवदत्तो दत्तः सत्याभामा भामा तेन प्रकारेण अत्रापि मनोरमा इत्यनेन प्रौढ़ मनोरमा। तो मनोरमा इति प्रयोगः पदैकदेशप्रयोगः। तो मनोरमा प्रौढ़ मनोरमा अर्धदेहं यस्य। तो प्रौढ़ मनोरमा जा वर्तते भट्टोजिदीक्षितेन निर्मिता सा प्रौढ़ मनोरमा लघुशब्देन्दुशेखरस्य अर्धदेहत्वेन वर्तते अर्धशरीरत्वेन वर्तते। अर्धशरीरमस्ति लघुशब्देन्दुशेखरस्य। तर्हि मनोरमो मार्धदेहं लघुशब्देन्दुशेखरम्। मनोरमो मार्धदेहं
लघु शब्देन्दु अथ च लघु शब्देन्दु शेखरम ईश्वर पक्षे भी गच्छति मनोरमो मार्धदेहम फणिसम नत्वा फणिसम अर्थात शिवम नत्वा तो मनोरमो मार्धदेहम फणिसम नत्वा मनोरमो मार्धदेहम अथ च अर्थ प्रकाशकम अथ च लघु शब्देन्दु शेखरम इति त्रीणि अपि विशेषणानि फणिसस्यापि भवितुमर्हन्ति। एतानि त्रीणि विशेषणानि फणिसस्यापि भवितुमर्हन्ति। अथ च अर्थप्रकाशकं मनोरमो मार्धदेहं लघुशब्देन्दुशेखर ग्रन्थस्य विशेषण एतद्द्वयम् अर्थात् अर्थप्रकाशकम् इति एकं विशेषणं मनोरमो मार्धदेहम् इति अपरं च विशेषणं लघुशब्देन्दुशेखरम् इति ग्रन्थस्य भवितुम् अर्हति। लघुशब्देन्दुशेखरं शब्दस्य लघवः शब्दा इति लघुशब्दा इदानीं लघुशब्देन्दुशेखरम् इत्यस्य विग्रहः प्रदर्श्यते ग्रन्थपक्षे लघुशब्देन्दुशेखरम् इत्यस्य ग्रन्थपक्षे अर्थप्रकाशकम् इत्यस्य अर्थस्य प्रकाशकम् अर्थप्रकाशकं मनोरमो मार्धदेहम् इत्यस्य अर्थ विग्रहस्य मनोरमा अर्थात् प्रौढमनोरमा एव उमा और शैव अर्धदेहो जस्य मनोरमो मार्धदेहं प्रौढमनोरमा एव उमा और शैव अर्धदेहो जस्य प्रौढमनोरमा एव उमा वर्तते और सा प्रौढमनोरमा अर्धदेहं जस्य इति एकं विशेषणम्। अथवा मनोरमायाः अर्धं द्यति खण्डयति इति प्रौढ इति मनोरमो मार्धदा इहा चेष्टा यस्य तम मनोरमो मार्धदेहं ग्रन्थपक्षे विग्रह भवितुमर्हति। ग्रन्थपक्षे विग्रहद्वयं प्रदर्शितं मया मनोरमो मार्धदेहम् इत्यस्य एकं विशेषणं मनोरमा एव उमा मनोरमोमा अर्धदेहं जस्य मनोरमो मार्धदेहं तम मनोरमो मार्धदेहं लघुशब्देन्दुशेखरं ग्रन्थपक्षे इति विग्रहः भवितुमर्हति मनोरमो मार्धदेहम् इत्यस्य अपरस्य विग्रहः मनोरमा एव उमा मनोरमोमा अर्धं द्यति खण्डयति इति मनोरमो मार्धदा इहा चेष्टा यस्य मनोरमो मार्धदेहं तम मनोरमो मार्धदेहम् अर्थात प्रौढमनोरमायाः अर्धखण्डनस्य इहा चेष्टा जस्य ग्रन्थस्य वर्तते। अर्थात प्रौढमनोरमा ग्रन्थस्य अर्धस्य अत्र खण्डनं विहितमस्ति लघुशब्देन्दुशेखरग्रन्थे इति आगच्छति। तर्हि मनोरमो मार्धदेहं लघुशब्देन्दुशेखरम् इत्यस्य अर्थ ग्रन्थपक्षे लघवः एव शब्दा लघुशब्दा एव इन्दुः लघुशब्दा एव इन्दुः लघुशब्देन्दुः शेखरे यस्य सः लघुशब्देन्दुः शेखरः प्रधानः यस्य सः लघुशब्देन्दुशेखरः तं लघुशब्देन्दुशेखरं तं ते इत्यस्य कर्म अस्ति। अर्थात लघुशब्दाः अत्र वर्तन्ते अर्थबाहुल्यम् अस्ति यद्यपि शब्दानाम् अल्पता वर्तते तथा च अर्थानां बाहुल्यं वर्तते इति प्रतीयते। अत्र शब्द बाहुल्यं नास्ति लघुशब्देन्दुशेखरे अर्थबाहुल्यम् अस्ति अतः उक्तं लघुशब्देन्दुशेखरम् अर्थात लघुः एव शब्दाः लघुशब्दा एव इन्दुः लघुशब्देन्दुः शेखरः प्रधानः यस्य तं लघुशब्देन्दुशेखरं तनुते लघुशब्देन्दुशे एतादृशं
ग्रंथम अहम तनुते मैंने अयम नागेशः तनुते विस्तारयति कह नागेशः कीदृशं लघुशब्दं शेखरं तनुते विस्तारयति नागेशः यत्र अर्थबाहुल्यमस्ति शब्दानां न्यूनता वर्तते तादृशानाम् अस्मिन् ग्रन्थे अर्थबाहुल्यमस्ति और शब्दस्य न्यूनता वर्तते तादृशस्य शेखरस्य विस्तारं करोति नागेशः लघुशब्दं शेखरम् और अर्थस्य प्रकाशकम् अर्थस्य प्रकाशकं तर्हि अर्थस्य प्रकाशकं तर्हि इदानीं ग्रन्थपक्षे विग्रहः जातः अर्थप्रकाशकम् अर्थस्य प्रकाशकं मनोरमो मार्धतेऽहं प्रौढमनोरमो मार्धतेऽहं लघुशब्देन्दुशेखरं तनुते विस्तारयति किं कृत्वा फणिसं नत्वा इति एकः अर्थः। ईश्वरपक्षे च विग्रहः कीदृशः विग्रहः लघुशब्देन्दुशेखरस्य इत्यस्य अर्थप्रकाशकम् इत्यस्य मनोरमो मार्धतेऽहम् इत्यस्य तर्हि इदानीम् ईश्वरपक्षे विग्रहः प्रदर्श्यते। ईश्वरपक्षे अर्थस्य प्रकाशकम् अर्थस्य अर्थात् अर्थपदेन अत्र जगत् गृह्यते निखिलप्रपञ्चभूतं जगत् गृह्यते अर्थपदेन तर्हि अत्र निखिलप्रपञ्चभूत जगतरूपार्थस्य प्रकाशकं फणिसम् अर्थात जगत विवर्त रूपमस्ति फणिसस्य विवर्त रूपं जगत् वर्तते तर्हि जगतः प्रकाशनं कस्मात् जायते फणिसात् जायते फणिसपदेन शिवरूप अर्थः गृह्यते तर्हि फणिसात् एव जगत् विवर्त रूपं वर्तते तर्हि अर्थप्रकाशकम् अर्थात् निखिल प्रपञ्चभूतं जगत् वर्तते तर्हि जगद्रूप अर्थस्य प्रकाशकं फणिसं नत्वा तर्हि अर्थप्रकाशकम् इत्यस्य विग्रहः ईश्वरपक्षे जातः तर्हि अत्र अर्थपदेन यदा जगत् गृह्यते तदानीम् अर्थप्रकाशकम् इति विशेषणं भवति फणिसम् इत्यस्य मनोरमो मार्धतेऽहम् इत्यपि विशेषणं फणिसम् इत्यस्य भवितुमर्हति ईश्वरपक्षे तर्हि विग्रहः कीदृशः तर्हि मनोरमा या उमा मनोरमा मनोहरा इदानीं प्रौढमनोरमा नाङ्गीकर्तव्या ग्रन्थपक्षे मनोरमा पदेन प्रौढमनोरमा ईश्वरपक्षे मनोरमा पदेन मनोहरा मनोरमा मनोहरा या उमा मनोरमा या उमा सा मनोरमोमा तादृशी मनोहारिणी या उमा वर्तते सा उमा मनोरमोमा सा मनोरमोमा सा उमा अर्धदेहं यस्य अर्धदेहत्वेन कस्य वर्तते शिवस्य अर्धदेहः वर्तते तर्हि मनोरमोमा अर्धदेहं यस्य तम अर्धदेहं मनोरमो मार्धदेहम् अर्थात मनोरमो मार्धदेहं फणिसं नत्वा मनोरमो मार्धदेहम् अथ च निखिलप्रपञ्चभूतम् अर्थात् अर्थप्रकाशकं फणिसं नत्वा लघुशब्देन्दुशेखरः इत्यस्य विग्रहः तदानीं लघुशब्देन्दुशेखरः इत्यपि विशेषणं भवितुमर्हति फणिसम् इत्यत्र कथं तदानीं कः विग्रहः तदानीं विग्रहः लघवः शब्दा लघुशब्दा लघु शब्दा इव इंदु लघु शब्देन्दु तर्हि लघु शब्दा इव इंदु लघु शब्देन्दु लघु शब्देन्दु पदेन इंदु शब्देन चंद्रग्राह्य तर्हि लघु शब्देन्दु शेखरे शब्दरूपः च इंदु वर्तते लघु शब्दरूपः इंदु चंद्रः शेखरे मूर्धनि वर्तते जस्य कस्य वर्तते शिवस्य मूर्धनि चंद्रः वर्तते तर्हि लघवः शब्दाः लघुशब्दाः इव इंदुः लघुशब्देन्दुः शेखरे यस्य
लक्षशब्देन्दु शेखरः तं लक्षशब्देन्दु शेखरं फणीशं नत्वा। तर्हि इदानीं ग्रन्थपक्षे ईश्वरपक्षे च मनो अर्थप्रकाशकम् इत्यस्य मनोरमो मार्धदेहम् इत्यस्य लक्षशब्देन्दुशेखरम् इत्यस्य च विग्रहद्वयं भवितुमर्हति ग्रन्थपक्षे ईश्वरपक्षे च। अत्र एकः प्रश्नः जागर्ति यत् पातञ्जलि महाभाष्ये, तर्हि अत्र पातञ्जलि महाभाष्ये पतञ्जलिना निर्मितं चेत् महाभाष्यम् इति एकः अर्थः वर्तते। द्वितीयश्च अत्र तर्हि महाभाष्ये इति उच्चारित्य अत्र प्रश्नः जागर्ति, महाभाष्ये इति उच्चारित्य सत्येव पतञ्जलि निर्मित महाभाष्यस्य ग्रहणं भवितुमर्हति, पातञ्जलि इति विशेषणं किमर्थं? तर्हि पातञ्जलि इति विशेषणेन आचार्यस्य नामग्रहणं मंगलाय भवति। अस्मात् कारणादेव मंगलार्थम् आचार्यस्य पतञ्जले भगवतः पतञ्जले स्मरणं कृतमस्ति अत्र मंगलाचरणे इति एकं समाधानम्। अपरञ्च समाधानं पतञ्जलिना निर्मितं योगशास्त्रमपि वर्तते। योगशास्त्रस्यापि कर्ता पतञ्जलिः, भगवान् पतञ्जलिदेव। महाभाष्यस्यापि कर्ता भगवान् पतञ्जलिः। तर्हि पातञ्जल शब्देन अत्र योगशास्त्रं गृह्यते। पातञ्जले अर्थात् योगशास्त्रे, महाभाष्ये व्याकरण महाभाष्ये कृतभूरि परिश्रमः नागेशः चेन विनापि समुच्चयो भवति। चकारं विनापि क्वचित् समुच्चयो भवति। अत्र चार्थः प्रतीयते, चकार शब्द प्रयोगो नास्ति। चेन विनापि समुच्चयः इति नियमानुसारेण अत्र पातञ्जल शब्देन योगशास्त्रं गृह्यते। तो पातञ्जले महाभाष्ये कृतभूरि परिश्रमः। तो इदानीं स्पष्टमस्ति। अद्य एतावदेव स्यात्। आगामी कक्षायां पुनः अपरां पङ्क्तिमादाय आगमिष्यामः। अस्तु, अद्य एतावदेव। भवद्भ्यः सर्वेभ्यः धन्यवादाः।